మాధ్యంతరం శాఖ క్రమాంతం పరీక్ష ఇది. तपुक्षते अग्ने चुब्बा चुब्बा पतंगान असंदितः असंदित इत्यपायुः पायुर्विषः विषो अस्याः अदब्धः इत्यदब्धः जोनः नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृक्षे नमो वृद्धाय च सवृद्धे च नमो वृद्धाय च सवृद्धे अग्ने पृथ्वी सुमत्यम् अवाजेषु यं जुनाः संयन्ताः सह यन्ताः शिश्वादीः इषाः स्वाहा आददे रावासि क्षीरम् इमम् अधिपतये नमः. ओम श्री महासरस्वती नमः. ओम श्री गुरुभ्यो नमः. हरि ओम. याज्ञवल्क्यसमारम्भां कल्पयोगीशमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. ओम पवित्रेष्ठो वैष्णव सदा उपाभूते अत्रावितरः मादयध्वं यथा भागमति यथा भागम् औरुषाय सदा अत्रावितरः मादयध्वं यथा भागमति यथा भागम् औरुषायध्वं सर्पानि अश्विभ्यां पच्यस्व अश्विभ